श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे पञ्चसप्ततितमः सर्गः। दिवन्तु तस्यां यातायां शबर्यां स्वेन तेजसा लक्ष्मणेन सह भ्रात्रा चिन्तयामास राघवः। स चिन्तयित्वा धर्मात्मा प्रभावं तं महात्मनां हितकारिणमेकाग्रं लक्ष्मणं राघवोऽब्रवीत्। दृष्टोऽयमाश्रमः सौम्या बह्वाश्चर्यः कृतात्मनाम् विश्वस्तमृगशार्दूलः नानाविहगसेवितः। सप्तानां च समुद्राणां येषु तीर्थेषु लक्ष्मण उपस्पृष्टं च विधिवत् पितरश्चापि तर्पिताः। प्रणष्टमशुभं तत्तत् कल्याणं समुपस्थितं तेन तत्त्वेन हृष्टं मे मनो लक्ष्मणसम्प्रति। हृदये हि नरव्याघ्र शुभमाविर्भविष्यति। तदागच्छ गमिष्यामि पम्पां तां प्रियदर्शनाम्। ऋष्यमूको गिरिर्यत्र नातिदूरे प्रकाशते यस्मिन् वसति धर्मात्मा सुग्रीवोऽंशुमतः सुतः नित्यं वालिभयात्रस्तः चतुर्भिः सह वानरैः। अभित्वरे च तं द्रष्टुं सुग्रीवं वानरर्षभं तदधीनं हि मे सौम्या सीतायाः परिमार्गणम्। एवं ब्रुवाणं तं धीरं रामं सौमित्रिरब्रवीत्। गच्छावः त्वरितं तत्र ममापि त्वरते मनः। आश्रमात्तु ततस्तस्मात् निष्क्रम्य स विशाम्पतिः आजगाम ततः पम्पां लक्ष्मणेन सह प्रभुः। स ददर्श ततः पुण्याम् उदारजनसेविताम् नानाद्रुमलताकीर्णां पम्पां पानीयवाहिनीम्। पद्मैः सौगन्धिकैः ताम्रां शुक्लां कुमुदमण्डलैः नीलां कुवलयोद्घाटैः बहुवर्णां कुथामिव। सतामासाद्य वै रामः दूरादुदकवाहिनीं मतङ्गसरसं नाम ह्रदं समवगाहता। अरविन्दोत्पलवतीं पद्मसौगन्धिकायुतां पुष्पितां रवणोपेतां बर्हिणोद्घुष्टनादितां तिलकैर्बीजपूरैश्च धवैः शुक्लद्रुमैस्तथा पुष्पितैः करवीरैश्च पुन्नागैश्च सुपुष्पितैः मालतीकुन्दगुल्मैश्च भाण्डीरैर्निचुलैस्तथा। अशोकैः सप्तपर्णैश्च
केतकैरतिमुक्तकैः अन्यैश्च विविधैर्वृक्षैः प्रमदामिव भूषिताम् समीक्षमाणौ पुष्पाढ्यम् सर्वतो विपुलद्रुमम् कोयष्टिकैश्चार्जुनकैः शतपत्रैश्च कीरकैः एतैश्चान्यैश्च विहगैः नादितं तु वनं महत् ततो जग्मतुरौ व्यग्रौ राघवौ सुसमाहितौ तद्वनं चैव सरसः पश्यन्ते शकुनैर्युतम् स ददर्श ततः पम्पाम् सीतवारिनिधिं शुभाम् तिलकाशोकपुन्नागवकुलोद्दालकासिनीम् स रामो विविधान् वृक्षान् सरांसि विविधानि च पश्यन् कामाभिसन्तप्तः जगाम परमं ह्रदम् पुष्पितोपवनोपेताम् सालचम्पकशोभिताम् षट्पदौघसमाविष्टाम् श्रीमतीम् अतुलप्रभाम् स्फटिकोपमतोयाढ्याम् श्लक्ष्णवालुकसन्तताम् सताम् दृष्ट्वा पुनः पम्पाम् पद्मसौगन्धिकैर्युताम् इत्युवाच तदा वाक्यम् लक्ष्मणम् सत्यविक्रमः अस्यास्तीरे तु पूर्वोक्तः पर्वतो धातुमण्डितः ऋष्यमूक इति ख्यातः पुण्यः पुष्पितपादपः हरे रुक्षरजो नाम्नः पुत्रस्तस्य महात्मनः अध्यास्ते तं महावीर्यः सुग्रीव इति विश्रुतः सुग्रीवमभिगच्छत्वं वानरेन्द्रं नरर्षभ इत्युवाच पुनर्वाक्यं लक्ष्मणं सत्यविक्रमम् राज्यभ्रष्टेन दीनेन तस्यामासक्तचेतसा कथं मया विना शक्यं सीतां लक्ष्मणा जीवितुम् इत्येवमुक्त्वा मदनाभिपीडितः स लक्ष्मणं वाक्यमनन्यचेतसं विवेश पम्पां तटिनीं मनोरमां रघूत्तमः शोकविषादयन्त्रितः ततो महद्वर्त्म सुदूरसङ्क्रमम् क्रमेण गत्वा प्रविलोकयन् वनम् ददर्श पम्पां शुभदर्शकाननाम् अनेकनानाविध पक्षिजालकाम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 75तमः सर्गः।